श्री गायत्री कवचम याज्ञवल्क्य उवाच स्वामीं सर्वजगन्नाथा संशयोस्ति महान् मम चतुष्षष्टिकलानां च पातकानां च तत्त्वदा मुच्यते केन पुण्येन ब्रह्मरूपं कथं भवेत् देहश्च देवतारूपो मन्त्ररूपो विशेषतः क्रमतः श्रोतुमिच्छामि कवचं विधिपूर्वकं ब्रह्म उवाच अस्य श्रीगायत्री कवचस्य ब्रह्मविष्णुरुद्रारुषयः ऋग्यजुसामाधर्वाणि चंदांसि परब्रह्मस्वरूपिणी गायत्री देवता भूर्भीजं भुवः शक्तिः स्वः कीलकं श्रीगायत्री प्रीत्यर्थे जपे विनियोगः ऋष्यादिन्यासः ॐ ब्रह्मविष्णुरुद्रऋषिभ्यो नमः शिरसि ऋग्यजुसामाधर्वच्छन्दोभ्यो नमः मुखे परब्रह्मस्वरूपिणी गायत्री देवतायै नमः हृदि भूः बीजाय नमः गुह्ये भुवः शक्तये नमः पादयोः स्वकीलकाय नमः नाभौ विनियोगाय नमः सर्वांगे करण्यासः ॐ भूर्भुवस्वः तत्सवितुरिति अंगुष्टाभ्यां नमः ॐ भूर्भुवस्वः वरेण्यमिति तर्जनीभ्यां नमः ॐ भूर्भुवस्वः भर्गो देवस्येति मध्यमाभ्यां नमः ॐ भूर्भुवः स्वः धीमहीति अनामिकाभ्यां नमः ॐ भूर्भुवः स्वः धियो यो नहीति कनिष्ठिकाभ्यां नमः ॐ भूर्भुवः स्वः प्रचोदयादिति करतलकरपृष्ठाभ्यां नमः अङ्गन्यासः ॐ भूर्भुवः स्वः तत्सवितुरिति हृदयाय नमः ॐ भूर्भुवः स्वः वरेण्यमिति शिरसे स्वाहा ॐ भूर्भुवः स्वः भर्गो देवस्येति शिखायै वषट् ॐ भूर्भुवः स्वः धीमहीति कवचाय हुम् ॐ भूर्भुवः स्वः धियो यो नः इति नेत्रत्रयाय औषट् ॐ भूर्भुवः स्वः प्रचोदयादिति अस्त्राय फट् प्रार्थना वर्णास्त्रं कुण्डिकाहस्तां शुद्धनिर्मलज्योतिषीं सर्वतत्त्वमयीं वन्दे गायत्रीं वेदमातरम् अथ ध्यानम् मुक्ता विद्रुमहे मनीलधवलच्छायैर्मुखैः श्रीक्षणैर्युक्तामिन्दुनिबद्धरत्नमुकुटां तत्त्वार्धवर्णात्मिकां गायत्रीं वरदाभयां कुशकशां शूलं कपालं गुणम् शङ्कं चक्रमथारविन्दयुगलं हस्तैर्वहन्तीं भजे अथ कवचम् ॐ गायत्री पूर्वतः पातु सावित्री पातु दक्षिणे ब्रह्मविद्या च मे पश्चादुत्तरे मां सरस्वती पावकीं मे दिशं रक्षेत् पावकोज्ज्वलशालिनी यातु धानीं दिशं रक्षेद् यातु धानगणार्दिनी पावमानीं दिशं रक्षेत् पवमानविलासिनी दिशं रौद्रीमवतु मे रुद्राणी रुद्ररूपिणी ऊर्ध्वं ब्रह्माणी मे रक्षेदथस्ताद्वैष्णवी तथा
एवं दशदिशो रक्षेत् सर्वतो भुवनेश्वरी। ब्रह्मास्त्रस्मरणादेवा वाचां सिद्धिः प्रजायते। ब्रह्मदण्डश्च मे पातु सर्वशस्त्रास्त्रभक्षकः। ब्रह्मशीर्षस्तथा पातु शत्रूणां वधकारकः। सप्तह्यः हृतयः पान्तु सर्वदा बिन्दुसंयुतः। वेदमाता च मां पातु सरहस्या सदैवता। देवी सूक्तं सदा पातु सहस्राक्षरदेवता। चतुःषष्टिकला विद्या दिव्याद्या पातु देवता। बीजशक्तिश्च मे पातु पातु विक्रमदेवता। तत्पदं पातु मे पादौ जंगे मे सवितुः पदम्। वरेण्यं कटिदेशं तु नाभिं भर्गस्तदैव च। देवस्य मे तु हृदयं धीमहीति गलं तथा। धियो मे पातु जिह्वायां यः पदं पातु लोचने। ललाटेन पदं पातु मूर्धानं मे प्रचोदयात्। तद्वर्णः पातु मूर्धानं सकारः पातु फालकम्। क्षीमे विकारस्तु श्रोत्रं रक्षेत्तु कारकः। नासापुटे वकारो मेरेकारस्तु कपोलयोः। निकारस्त्वधरोष्टे च यकारस्तूर्ध्वोष्टके। आस्तमध्ये भकारस्तुर्गोकारस्तु कपोलयोः। देकारः कण्ठदेशे च वकारः स्कन्ददेशयोः। स्यकारो दक्षिणं हस्तं धीकारो वामहस्तकम्। मकारो हृदयं रक्षेद्धिकारो जठरं तदा। धिकारो नाभिदेशं तु योकारस्तु कटिद्वयम्। गुह्यं रक्षतु योकारा ऊरु मेनः पदाक्षरम्। प्रकारो जानुनी रक्षेच्छोकारो जङ्गदेशयोः। दकारो गुल्फदेशं तु यत्कारः पादयुग्मकम्। जातवेदेति गायत्री त्र्यम्बकेति दशाक्षरा। सर्वतः सर्वदा पातु आपो ज्योतीति षोडशी। कवचं दिव्यं बाधासितविनाशकम्। चतुःषष्टिकला विद्या सकलैश्वर्यसिद्धिदम्। जपारम्भे च हृदयं जपान्ते कवचं पठेत्। श्रीगो ब्राह्मणमित्रादिद्रोहाद्यखिल पातकैः मुच्यते सर्वपापेभ्यः। परं ब्रह्मादिगच्छति। पुष्पाञ्जलिं च गायत्रा मूले नैव पठेत् सकृत्। शतसहस्रवर्षाणां पूजायाः फलमाप्नुयात्। भूर्जपत्रे लिखित्वैतत् स्वकण्ठे धारयेद्यदि। शिखायां दक्षिणे बाहौ कण्ठे वा धारयेद्बुधः। त्रैलोक्यं क्षोभयेत् सर्वं त्रैलोक्यं दहति क्षणात्। पुत्रवान् धनवान् श्रीमान् नाना विद्यानिधिर्भवेत्। ब्रह्मास्त्रादीनि सर्वाणि तदङ्गस्पर्शनात् ततः। भवन्ति तस्य तुल्यानि किमन्यत् कथयामि ते। अभिमन्त्रितगायत्री कवचं मानसं पठेत्। तज्जलं पिबतो नित्यं पुरश्चर्याफलं भवेत्। लघुसामान्यकं मन्त्रं महामन्त्रं तथैव च।
यो वेति धारणां युञ्जन् जीवन्मुक्ता समुच्यते सप्तव्याहृतयो विप्रा सप्तावस्थाः प्रकीर्तिताः सप्त जीवसता नित्यं व्याहृति अग्निरूपिणी प्रणवे नित्ययुक्तस्या ह्यहृतिषु च सप्तसु सर्वेषामेव पापानां सङ्करे समुपस्थिते शतं सहस्रमभ्यर्च्या गायत्री पावनं महत् दशशतमश्चोत्तरशतं गायत्री पावनं महत् भक्तिमान्यो भवेद्विप्रः सन्ध्याकर्म समाचरेत् काले काले तु कर्तव्यं सिद्धिर्भवति नान्यदा प्रणवं पूर्वमुद्धृत्या भूर्भुवस्वस्तथैव च तुर्यं सहैव गायत्री जप एवमुदाहृतम् तुरीयपादमुसृज्य गायत्रीं च जपेद्विजः समूढो नरकं याति कालसूत्रमदोगतः मन्त्रादौ जननं प्रोक्तं मन्त्रान्ते मृतसूतकम् उभयोर्दोषनिर्मुक्तं गायत्री सफला भवेत् मन्त्रादौ पाशबीजं च मन्त्रां ते कुशबीजकं मन्त्रमध्ये तु या माया गायत्री सफला भवेत् वाचिकं त्वेकमेव स्यादुपां सुशतमुच्यते सहस्रं मानसं प्रोक्तं त्रिविधं जपलक्षणम् अक्षमालां च मुद्रां च गुरोरपि न दर्शयेत् जपं चाक्षस्वरूपेण नामिका मध्यपर्वणि अनामा मध्ययाहीना कनिष्ठादिक्रमेण तु तर्जनी मूलपर्यन्तं गायत्री जपलक्षणम् पर्वभिस्तु जपे देवामन्यत्र नियमः स्मृतः गायत्र्या वेदमूलत्वाद्वेदः पर्वसु गीयते दशभिर्जन्म जनितं शतेनैव पुरा कृतं त्रियुगं तु सहस्राणि गायत्री हन्ति किल्बिषम् प्रातः कालेषु कर्तव्यं सिद्धिविप्रो यच्छति नादालये समाधिश्च संज्ञायां समुपासते अङ्गुल्यग्रेण यज्ञप्तं यज्ञप्तं मेरुलङ्गने असङ्ख्यया च यज्ञप्तं तज्जप्तं निष्फलं भवेत् विना वस्त्रं प्रकुर्वीता गायत्री निष्फला भवेत् वस्त्रपुच्छं न जानाति वृथा तस्य परिश्रमः गायत्रीं तु परित्यज्य अन्यमन्त्रमुपासते सिद्धान्नं च परित्यज्य भिक्षामटति दुर्मतिः ऋषिश्चन्दो देवताख्या बीजशक्तिश्च कीलकं विनियोगं न जानाति गायत्री निष्फला भवेत् वर्णमुद्रा ध्यानपदमावाहनविसर्जनं दीपं चक्रं न जानाति गायत्री निष्फला भवेत् शक्तिन्यासस्तदास्तानं मन्त्रसम्बोधनं परं त्रिविधं यो न जानाति गायत्री निष्फला भवेत् पञ्चोपचारकांश्चैव होमद्रव्यं तथैव च पञ्चाङ्गं च विना नित्यं गायत्री निष्फला भवेत् मन्त्रसिद्धिर्भवेज्जातु विश्वामित्रेण भाषितं व्यासोवाच स्पतिं जीवस्तुता देवी तपःस्मृतौ देवी।
जप्तासहस्रं साह्युपपातकनाशिनी लक्षजाप्येतदा तच्च महापातकनाशिनी कोटिजाप्येण राजेन्द्र यदिच्छति तदाप्नुयात् न देयं परशिष्येभ्यो ह्यभक्तेभ्यो विशेषतः शिष्येभ्यो भक्तियुक्तेभ्यो ह्यन्यदा मृत्युमाप्नुयात् इति श्रीमद्वसिष्ठसंहितायां श्रीगायत्रीकवचं सम्पूर्णम्।